नमस्ते प्रिय प्रेक्षकाः मेल्पत्तूर् नारायणभट्टदिरिपादस्य नारायणीयस्य भक्तिप्रार्थना इति तृतीयदशकात् समुद्धृतं पद्यमिदं भवद्भक्तिस्थावत् प्रमुखमधुरा त्वद्गुणरसात् किमप्यारूढा चेत् अखिलपरितापप्रशमनी पुनश्चान्दे स्वान्दे विमलपरिबोधोदयमिळन्महानन्दाद्वैतं दिशति किमदः प्रार्थ्यमपरम् अद श्लोकस्य पदच्छेदः भवद्भक्तिः तावद् प्रमुखमधुरा त्वद्गुणरसात् किम् अपि आरूढा चेद् अखिलपरितापप्रशमनी पुनः च अन्ते स्वान्ते विमलपरिबोधोदयमिळन्महानन्दाद्वैतं दिशति अतः अपरं किं प्रार्थ्यम् अथ श्लोकस्य अस्य सारांशः भवतः गुणाधिगताहेतोः भक्तानां भवति जनिता भक्तिः प्रथमतया माधुर्ययुक्ता ततः परं वर्धयित्वा सकलसन्तापान् नाशयति च अन्ते निर्मलज्ञानोदयेन परमानन्द ऐक्यं प्रददाति च अतः परं किं न अस्ति। धन्यवादः।